इन्द्रश्रेष्ठानि द्रवीणानि धेहि चित्तिं दक्षस्य सुभगत्वमस्मे पोषं रयीणामरिष्टिं तनूनां स्वात्मानं वाचः सूदिनत्वमह्ना इन्द्रश्रेष्ठानि श्रेष्ठानि इन्द्रेन्द्रश्रेष्ठानि द्रवीणानि द्रवीणानि श्रेष्ठानि इन्द्रेन्द्र श्रेष्ठानि द्रवीणानि श्रेष्ठानि द्रवीणानि द्रवीणानि श्रेष्ठानि श्रेष्ठानि द्रवीणानि धेहि धेहि द्रवीणानि श्रेष्ठानि श्रेष्ठानि द्रवीणानि देहि द्रवीणानि धेहि धेहि द्रवीणानि द्रवीणानि धेहि चित्तिं चित्तिं धेहि द्रवीणानि द्रवीणानि धेहि चित्तिं धेहि चित्तिं चित्तिं धेहि धेहि चित्तिं दक्षस्य दक्षस्य चित्तिं धेहि धेहि चित्तिं दक्षस्य चित्तिं दक्षस्य दक्षस्य चित्तिं चित्तिं दक्षस्य सुभगत्वं सुभगत्वं दक्षस्य चित्तिं चित्तिं दक्षस्य सुभगत्वं दक्षस्य सुभगत्वं सुभगत्वं दक्षस्य दक्षस्य सुभगत्वमस्मे अस्मे सुभगत्वं दक्षस्य दक्षस्य सुभगत्वमस्मे सुभगत्वमस्मे अस्मे सुभगत्वं सुभगत्वमस्मे सुभगत्वमिति सुभगत्वम् अस्मे इत्यस्मे पोषं रयीणां रयीणां पोषं पोषं रयीणाम् अरिष्टिं अरिष्टिं रयीणां पोषं पोषं रयीणाम् अरिष्टिं रयीणाम् अरिष्टिम् अरिष्टिं रयीणां रयीणाम् अरिष्टिं तनूनां तनूनाम् अरिष्टिं रयीणां रयीणाम् अरिष्टिं तनूनाम् अरिष्टिं तनूनां तनूनाम् अरिष्टिम् अरिष्टिं तनूनां स्वात्मानं स्वात्मानं तनूनाम् अरिष्टिम् अरिष्टिं तनूनां स्वात्मानं तनूनां स्वात्मानं स्वात्मानं तनूनां तनूनां स्वात्मानं वाचो वाचः स्वात्मानं तनूनां तनूनां स्वात्मानं वाचः स्वात्मानं वाचो वाचः स्वात्मानं स्वात्मानं वाचः सूदिनत्वं सूदिनत्वं वाचः स्वात्मानं स्वात्मानं वाचः सूदिनत्वं वाचः सूदिनत्वं सूदिनत्वं वाचो वाचः सूदिनत्वमह्ना मह्ना सूदिनत्वं वाचो वाचः सूदिनत्वमह्ना सूदिनत्वमह्ना मह्ना सुदिनत्वं सुदिनत्वमह्ना सुदिनत्वमिति सुदिनां त्वम् अह्नामित्यह्ना